सहस्रशीलेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिग्वं सर्वतस्कृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदग्ं सर्वं यद्भूतं यच्च भाव्यं वा उतामृतत्वस्य सानो जगन्नेनातिरोहति एतावानस्य महिमा तो ज्यायाश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवत्पुनः ततो विश्वं विक्रामत्सासनानसने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिष्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः संवृतम्।